ॐ पञ्चनद्या सरस्वती पपयन्ति स्रोतसा सरस्वती रुपञ्जिता सुरेश भव सट्टामिलि पञ्चामृतमिशानिं समर्पयामि। प्रभस्वाश्री हनुमते नमः। सुरजाल ॐ सद्बाला सर्वसद्बाल मणिबाल दासना सेदा सेदा करुणते रुद्राय वसते करुणजामावलिता रुद्रानभ रूपाः पार्जन्याः। ॐ श्री हनुमते नमः। अनन्तादि अनन्त देवताभ्यो नमः। माला ॐ मल्लिकादिनि सुगन्धिनि माल्याचादिनि वैप्रभं मायाचानि पूजनार्थं पुष्पमाल्यं प्रदे गृह्यताम्। ॐ भुवस्वः श्री अनन्तादि अनन्त देवताभ्यो नमः। अक्षत ॐ अक्षण्णमे मदन्त शिव प्रिया धोगदा स्तोगदा सुखानुभव विभ्राण विनया मति जो जानविन्द्रते हरे पान पत्ता कसैली लवंग इलायची। ॐ मा हरे ॐ मा ॐ यदुरुहेण अभिखा देवाजिनवदन् वदावसंलोचासे राजङ्ग्रे महासरदवे ताम्रभूमि फलं समर्पयामि। भवस्वः श्री हनुमते नमः। रामदूताय नमः। नन्दादिनन्द देवताभ्यो नमः। दही चढ़ा देवे। ओम देवराम गारिकं सुवाजिनः सुरभिनो मुखाकृपणा आयु गोविदारिखत। ओम घृतम् विचय घृतमस्य जोनि घृते सुतो घृतमस्य धामनु घृतमावह मादसु स्वाहा घृतं रिखमोक्षव्यम्। ॐ मधुवादारिदाय ते मधुशरन्ति सिन्धवः माधुनः सन्दोखदेः मधुनतमुखमुदो खसो मधुमत पाठिमकुं रजः मधुदेवरस्तुनः पिता मधुमानो मनुत्र मधुमान् अस्तु सूर्यः महादुर्गावो भवन्तु नः। धूप के फूंगी। ओम कांडा कांडा प्ररोहन्ते वर्गा वर्गस्वरे वाणो दुर्वे प्रातनुसारेण सदेन च। शमीक पत्ता ओम जतो जतः समी हसे ततो नो अभयं गुरु सन्नः गुरु प्रजाभ्यो भयन्नः पशुभ्यः। सर्वोपचारार्थे श्री अनन्तादिनन्त देवताभ्यो नमः। अबीर हल्दी ॐ अहिर्वभोगैः भुजे दिवाहुञ्जायां परिबाधमानः सनो विश्वावयुनानि विद्वान् पुमान् पुमान् पुंसं परिबाध विश्वतः। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव बन्धनान् मृतोर्मुक्षीयमामृतात्। सिन्दूर ॐ सिन्धूरिव प्राधुने शोभनासो वादभ्रमियः पदयन्ते जवाः कृषधारार्भूनवाजिकाष्ठा भिन्नोर्विभिः भिन्नमानः। सिन्धुरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं हृदय गृह्यतां। रक्षा सूत्र तोड़ के चढ़ाओ जाओ। ओम सुजातो ज्योतिका सहस्रमवरोधमासत स्वाहा स्वाम्य विश्वरूपगुं सव्यय स्वाभिभावसु। एक बार जल दे दिया। ओम आपो हिष्ठामयो भुवस्थान ऊर्जे दधातना महेरणाय शिक्षसे। कुछ दक्षिणा ओम हिरण्यगर्भः समवर्तदाग्रे भूतस्य जातः पुत्रेक आसीद सदाधार पृथिव्यामुदेवा तस्मै देवाय हविषा विधेम। प्रसाद के स्पर्श कर जाओ। ओम नाभ्यासिदन्तरिशगुंसि कृष्णो समवर्तदा पृथिव्यां भूर्दिशः रुद्रा तथा लोकान् गवयन्ना अन्नपदेन्न सनो देहनमे वससुगुणः प्रदा तारन्धारिका ऊर्जन्नो देहि दिपदे चतुर्पदे जल। ॐ सद्वालः सर्वसद्वालो मणिवाल सासुरः सेदः सेदा सुरुणते रुद्राय वसुदाय गृणयामावलिता रुद्रानुभवरूपाः पार्जन्याः। दीपव्यक्षतों चन्द्रमा मनसो जातशसोः सूर्यो अजायत श्रोत्रा वायुष प्राणसमुखात् निरजायत। अगरबत्ती प्रक्षत ॐ बृहस्पतिरसुभूतो गन्धादिगन्धर्माद्रे सर्वदेवानां धूपोऽयं गृह्यता। हस्तप्रसादलम्बो गोविन्दाय नमः। हाताने धुवून घ्या।